शिव अभिषेक मंत्राः ओम पायः पृथिव्यां पाय ओखदीखो पाय दिव्यन्तरिक्षे पाय धाः पायस्वती प्रदिशः शान्तु मह्यां मा कामधेनु समुद्भूतं सर्वेषां जीवनं परम् पावनं यज्ञहेतुश्च पयः स्नानाय गृह्यताम् भगवते श्रीसाम्ब सदाशिवाय नमः पयः स्नानं समर्पयामि पयः स्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि ॐ दधिग्राप्णो अकारिखं जिष्णोरस्वस्य वाजिनः सुरभिनो मुखा करत्प्राण आयुगुं केतारिखत पयसस्तु समुद्भूतं मधुराम्लं शशिप्रभं दध्यानीतं मया देव स्नानार्थं प्रतिगृह्यताम् भगवते श्रीसाम्ब सदाशिवाय नमः दधिस्नानं समर्पयामि दधिस्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि ॐ घृतं हिमिक्षे घृतमस्य जो निर्घृते श्रेतो घृतं वस्य धाम अनुक्वधमा वह मादयस्व स्वाहा कृतं वृखभवक्षि हव्यां मा नवनीत समुत्पन्नं सर्वसंतोषकारकं घृतं तुभ्यं प्रदास्यामि स्नानार्थं प्रतिगृह्यतां भगवते श्रीसाम्ब सदाशिवाय नमः घृतस्नानं समर्पयामि घृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि ॐ मधुवातारिताय ते मधुशरन्ति सिन्धवः माधवीर्णः सन्तोखधीः मधुनक्तमुतोखसो मधुमत्पार्थिवकुं रजः मधुद्यौरस्तु नः पीता मधुमान्नो वनस्पतिर्मधुमा अस्तु सोर्जः माधवीर्गावो भवन्तु नः पुष्परेणु समुत्पन्नं सुस्वादु मधुरं मधु तेजः पुष्टिकरं दिव्यं स्नानार्थं प्रतिगृह्यताम् भगवते श्रीसाम्ब सदाशिवाय नमः मधुस्नानं समर्पयामि मधुस्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि ॐ अपागुं रसमुद्वयसगुं सोर्जे सन्तगुं समाहिताम् अपागुं रसस्य जो रसस्तम्बो गृहणाम्युतम Yeah.